వక్షస్థల నిత్యవాసీశ్వరీ దాసీభూత సమస్తదేవవనితాం లోకైకదీపాంకురాం శ్రీమన్మందకటాక్షలబ్ధ బిభవద్బ్రహ్మేంద్ర గంగాధరాం త్వాం త్రైలోక్య కుటుంబిని సరసిజాం వందే ముకుంద ప్రియాం. కళ్యాణోత్సవానికి వచ్చినటువంటి భక్తులకు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ ద్వారా వీక్షిస్తున్నటువంటి 50 మంది భక్త ప్రజానీకానికి శ్రీ పద్మావతి అమ్మవారి యొక్క ఆశీస్సులు. కళ్యాణోత్సవము జరుగుతున్నంతసేపు ఎవరు కూడా మాట్లాడకుండా ఎదురుగా కూర్చున్నాము. ఆ యొక్క అమ్మవారిని మనము ప్రార్థించాలనేటువంటి ఉద్దేశంతో ప్రతి ఒక్కరూ కూడా మనస వాచ కర్మన అమ్మవారిని మనస్సును అమ్మవారిపై లగ్నము చేసి అమ్మవారిని ప్రశాంతముగా దర్శనం అమ్మవారి కైంకర్యంలో పాల్గొనండి. మేము సంకల్పం చెప్తాము. సంకల్పం చెప్పినప్పుడు మీరు మీకు కావలసిన వారి యొక్క గోత్రనామములు మీ యొక్క గోత్రనామములు కూడా మనస్సులోనే స్మరించుకుంటూ అమ్మవారి యొక్క కళ్యాణోత్సవాలను వీక్షించండి. శుక్లాంబరధరం విష్ణుం జయవర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయే సర్వవిఘ్నోపశాంతయే. యశత్రదవక్తాక్షపారిసజ్జా పరిష్యతం విఘ్నం నిఘ్నం చ దదతం విశ్వక్షేణం సమాక్షయే. గోవింద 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 అద్య శ్రీ భగవతో మహాపురుషస్య ఆద్య బ్రహ్మణా విజయ ప్రాప్తే శ్వేతవరహాకల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమపాదే జంబోద్వీపే భరతవర్షే భరతఖండే మేరూః అశ్విన్నవర్తమానే వ్యవహారకే చాంద్రమానేన ప్రభవాది షష్ఠి సంవత్సరాణాం మధ్యే శ్రీ శోభకృతనామ సంవత్సరే దశమ్యాయాం వాసరః వాసరస్తు కృత్తికా నక్షత్రయుక్తాయాం శుభ నక్షత్ర శుభయోగ శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం అస్యాం శుభదితో శ్రీ భగవదాజ్ఞాయ భగవత్కైంకర్య రూపం శ్రీమన్నారాయణ ప్రీత్యర్థం శ్రీ భోగ శ్రీనివాసమేత శ్రీ పద్మావతి దివ్య శ్రీ చరణారవిందయోః రాజరాష్ట్ర అభివృద్ధ్యర్థం లోకక్షేమాభివృద్ధ్యర్థం సర్వేషాం మహాజనానాం క్షేమస్థైర్వీర విజయారోగ్య అష్ట ఐశ్వర్యాభివృద్ధ్యర్థం ధర్మార్థకామమోక్ష చతుర్విలఫల పురుషార్థ సిద్ధ్యర్థం ఇష్టకామ్యార్థ సిద్ధ్యర్థం మనోవాంఛతాఫలపూర్ణఫల సిద్ధ్యర్థం రాజద్వారీ సర్వకార్యానుకూల సిద్ధ్యర్థం శ్రీపద్మావతి పరిపూర్ణకటాక్ష సిద్ధ్యర్థం శ్రీపద్మావతి దివ్య శ్రీ చరణారవిందయోః ప్రాతకాల కళ్యాణోత్సవాంగ ఆచార్యముఖేన కారయిష్యే.
ब्रह्मणाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वी स्तनवो वीतपृष्ठाः तया मदन्तस्वधमाद्येषु वयज्ञस्यामपदयोरयीणां वैश्वानरो रश्मिभिर्मा पुनातो वातप्राणेने शिरोमयो भोः या वा पृथिवी पयसा पयोभिः कृतावरी यज्ञे मा पुनीतां बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनता येनापो दिव्यङ्कसः येन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संहृतकं रसं सर्वकं सपोतमश्नाति स्वदितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः संहृतकं रसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधोदकं पावमानी स्वस्त्ययनीः सुदुघाहि पयस्वतीः ऋषिभिः संहृतो रसः ब्राह्मणे सुमृतकं हितं पावमानीर्दिशन्तु नः इमं लोकमथो अमं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघाहि घृतश्च्युतः ऋषिभिः संहृतो रसः ब्राह्मणे सुमृतकं हितं तेन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मां राजापत्यं पवित्रं सुतोद्यामकं हिरण्मयं येन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रस्वनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीच्या यमो राजा प्रमृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु भोर्भवस्सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं सन्नो अस्तद्विपदे सञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। प्रजामति प्राजाम् आयुः धनं च बृहस्पति प्रसोदैर्बृहस्पति प्रसूतः यजमानः इह मार्षते आज्यम् असि सत्यम् असि सत्यस्याध्यक्षमित्यधि अक्षम् असि हविः असि वैश्वानरं वैश्वदेवमिति वैश्वदेवम् उत्पोतसुष्ममित्युत्पोता सुष्मं सत्योजा इति सत्यावोजाः सह असि सहमानम् असि सहस्वा अराधीः सहस्वा अराधीयतः सहस्वा वर्धनाः सहस्वा वर्धन्यतः सहस्रवीर्यमिति सहस्रवीर्यम् असि आज्न्वा आज्यस्य आज्यम् असि सत्यस्य सत्यम् असि सत्यायुरिति सत्या आयुः असि सत्यसुष्ममिति सत्या सुष्मम् असि सत्येन त्वा अभीति घारयामि तस्या ते भक्षीया
पञ्चानां त्वा वातानां यन्त्राय धर्त्राय गृह्णामि पञ्चानां त्वा ऋतूनां यन्त्राय धर्त्राय गृह्णामि पञ्चानां त्वा दिशां यन्त्राय धर्त्राय गृह्णामि पञ्चानां त्वा पञ्चजनानामिति पञ्चजनानां यन्त्राय धर्त्राय गृह्णामि चरोः त्वा पञ्चबिलस्येति पञ्चबिलस्य यन्त्राय धर्त्राय गृह्णामि ब्रह्मणः त्वा तेजसे यन्त्राय धर्त्राय गृह्णामि क्षत्राय क्षत्रस्य त्वा ओजसे यन्त्राय धर्त्राय गृह्णामि विषे त्वा यन्त्राय धर्त्राय गृह्णामि सुवीर्यायेति सुवीर्याय त्वा गृह्णामि सुप्रजास्त्वायेति सुप्रजाः त्वाय त्वा गृह्णामि रायः पोषाय त्वा गृह्णामि ब्रह्मवर्चसायेति ब्रह्म वर्चसाय त्वा गृह्णामि भोः अस्माकं हविः देवानाम् आशिषयित्या आशिषः यजमानस्य देवानां त्वा देवताभ्यः गृह्णामि कामाय त्वा गृह्णामि ध्रुवः असि ध्रुवः अहं सजातेष्विति सा जातेषु भूयासं धीरः चेत्ता वसुविदिति वसुवित् उग्रः असि उग्रः अहं सजातेष्विति सा जातेषु भूयासम् उग्रः चेत्ता वसुविदिति वसुवित् अभिभोरित्यभिभोः असि अभिभोरित्यभिभोः अहं सजातेष्विति सा जातेषु भूयासम् अभिभोरित्यभिभोः चेत्ता वसुविदिति वसुवित् युनच्मि त्वा ब्रह्मणा दैव्येन हव्याय अस्मै ओढवे जातवेद इति जातवेदः इन्धनाः त्वा सुप्रजस इति सुप्रजसः सुवीरा इति सुवीराः जोगजीवे मा बलिहट इति बलिहटः वयं ते यत् मे अग्ने अस्य यज्ञस्य ऋष्यात् यत् वा स्कन्दात् आज्यस्य उत विष्णो इति तेन हन्मि सपत्नं दुर्मरायुमिति दुः रायम् अयति येनं दधामि निरृत्या इति निहृत्याः उपस्थ इत्युपसे भूः भुवः सुवः उच्छुष्म इत्युतो शुष्मः अग्ने यजमानाय येदिः निशुष्म इति निशुष्मः अभिदासत इत्यभिदासते अग्ने देवेद्धेति देवा युद्धमन्विद्धेति मनो युद्धमन्द्रजिह्वेति मन्द्रजिह्वा अमर्त्यस्य ते होतः मूर्धन् येति जिघर्मीरायः पोषायां सुप्रजास्त्वायेति सुप्रजाः त्वाय सुवीर्यायेति सुवीर्याय मनः असि प्राजापत्यमिति प्राजापत्यं मनसा मा भूतेन येति विशापाक असि ऐन्द्री सपत्नक्षयनीति सपत्ना क्षयनी वाचा मा इन्द्रियेण येति विशावसन्तं ऋतूनां प्रीणामि सह मा प्रीतः प्रीणातु ग्रीष्मं ऋतूनां प्रीणामि सह मा प्रीतः प्रीणातु वर्षाः ऋतूनां प्रीणामि ताः मा प्रीताः प्रीणन्तु शरदं ऋतूनां प्रीणामि सा मा प्रीता प्रीणातु हेमन्तशिशिराविति हेमन्त शिशिरौ ऋतूनां प्रीणामि तौ मा प्रीतौ प्रीणीताम् अग्निसोमयोरित्यग्निसोमयोः अहं देवयज्ञयेति देवयज्ञया चक्षुष्मान् भूयासम् अग्नेः अहं देवयज्ञयेति देवयज्ञया अन्नाद इत्यन्नादः भूयासम् दब्धिः असि अदब्धः भूयासम् अमं दभेयम् अग्निसोमयोरित्यग्निसोमयोः अहं देवयज्ञयेति देवयज्ञया वृत्रहेति वृत्राः भूयासम् इन्द्राग्नियोरिति इन्द्राग्नियोः अहं देवयज्ञयेति देवयज्ञया इन्द्रियावि अन्नाद इत्यन्नादः भूयासम् इन्द्रस्य अहं देवयज्ञयेति देवयज्ञया इन्द्रियावि भूयासम् महेन्द्रस्येति महा इन्द्रस्य अहं देवयज्ञयेति देवयज्ञया जयमानं महिमानं गमेयम् अग्नेः सृष्टकृत इति सृष्टकृतः
अहं देवयज्ञयेति देवा यज्ञया आयुष्मान् यज्ञेन प्रतिष्ठामिति प्रतिष्ठां गमेयम् अग्निः मातुरिष्टादिदुः इष्टात् पातो सविता अघसकं सादित्यघासकं सात् यः मे अन्ति दूरे अरातीयति तं एतेन जयशं सुरूपवर्षवर्ण इति सुरूपवर्षवर्णे येति इमान् भद्रान् दुर्यान् अभियेति माम् अनुव्रतेत्यनुव्रतानीति वो शीर्षाणि मृड्भम् इडे येति अदिते येति सरस्वती येति रन्तिः असि रमतिः असि सूनरी असि जुष्टे जुष्टिं ते अशिया उपहूत इत्युपाहूते उपहवमित्युपाहवम् ते अशिया सा मे सत्या आसीरित्या आसी अस्या यज्ञस्य भूयात् अरेडदा मनसा तद् शकेयं यज्ञः दिवं रोहतो यज्ञः दिवं गच्छतो यः देवयान इति देवा यानः पन्थाः तेन यज्ञः देवान् अपीति येतो अस्मासो इन्द्रः इन्द्रियं दधातो अस्मान् रायः उत यज्ञाः सजन्ताम् अस्मासो सन्तो आशिषयित्या आशिषः सा नः प्रिया सुप्रदो ओर्तिरिति सुप्रदो ओर्तिः मघोने जुष्टिः असि जुषस्वा नः जुष्टा नः असि जुष्टिं ते गमेयं मनः ज्योतिः जुषताम् आज्यं विच्छिन्नमिति विच्छिन्नं यज्ञं समिति इमं दधातो बृहस्पतिः तनुताम् इमं नः विश्वे देवाः इह मादयन्ताम् मृध्ना पिन्वस्वा ददतः मे मा क्षयी कुर्वतः मे मा उपेति दशते प्रजापतेरिति प्रजापतेः भागः असि ऊर्जस्वान् पयस्वान् प्राणापानाविति प्राणा अपानौ मे पाहि समानव्यानाविति समानव्यानौ मे पाहि उदानव्यानावित्युदाना व्यानौ मे पाहि अक्षितः असि अक्षित्यै त्वा मा मे श्रेष्ठाः अमुत्र अमुष्मिन् लोके बर्हिषः अहं देवयज्ञयेति देवा यज्ञया प्रजावानिति प्रजावान् भूयासं नराशकं सस्य अहं देवयज्ञयेति देवा यज्ञया पशुमानिति पशुमान् भूयासम् अग्नेः सृष्टकृत इति सृष्टकृतः अहं देवयज्ञयेति देवा यज्ञया आयुष्मान् यज्ञेन प्रतिष्ठामिति प्रतिष्ठां गमेयम् अग्नेः अहम् उज्जितिमित्यदोजितिम् अनूदिति जेषं सोमस्य अहम् उज्जितिमित्यदोजितिम् अनूदिति जेषम् अग्नेः अहम् उज्जितिमित्यदोजितिम् अनूदिति जेषम् अग्निसोमयोरित्यग्नि सोमयोः अहम् उज्जितिमित्यदोजितिम् अनूदिति जेषम् इन्द्राग्नियोरिति इन्द्र अग्नियोः अहम् उज्जितिमित्यदोजितिम् अनूदिति जेषम् इन्द्रस्य अहम् उज्जितिमित्यदोजितिम् अनूदिति जेषम् महेन्द्रस्येति महा इन्द्रस्य अहम् उज्जितिमित्यदोजितिम् अनूदिति जेषम् अग्नेः सृष्टकृत इति सृष्टकृतः अहम् उज्जितिमित्यदोजितिम् अनूदिति जेषम् वाजस्य महाप्रसवेनेति प्रसवेन उद्ग्राभेणेत्युत ग्राभेण उदिति अग्रभेत् अथ सपत्नान् इन्द्रः मे निग्राभेणेति निग्राभेण निग्राभेणेति निग्राभेण अधरान् अकः उद्ग्राभमित्युत ग्राभं च निग्राभमिति निग्राभं च ब्रह्मदेवाः अविवर्धन् अथ सपत्नान् इन्द्राग्नि इति इन्द्र अग्नि मे विशोचीनान् वीति अस्य ताम् एति इमाः अग्मन् आशिषयित्या आशिषः
दोहकामा इति दोहकामाः इन्द्रवन्त इति इन्द्रवन्तः वनामहे धुक्षीमहे प्रजामिति प्राजाम् इषं रोहितेन त्वा अग्निः देवतां गमयतु हरिभ्यामिति हरिभ्यां त्वा इन्द्रः देवतां गमयतु एतसेन त्वा सूर्यः देवतां गमयतु वीति ते मुञ्चामि रसनामीति रश्मीन् वीति योक्त्रायानि परिजत्तनानि इति परिजत्तनानि धत्तात् अस्मासु द्रविणां यत् च भद्रं प्रेतिनः ब्रूतात् भागधानिति भागधान् देवतासु कृष्णाः संयोरिति संयोः अहं देवयज्जयेति देवयज्जया यज्ञेन प्रतिष्ठामिति प्रतिष्ठा गमेयं सोमस्य अहं देवयज्जयेति देवयज्जया सुरेता इति सुरेता आहारेतः धिषीय त्वष्टुः अहं देवयज्जयेति देवयज्जया पशूनां रूपं पुषेयं देवानां पत्नीः अग्निः गृहपतिरिति गृहपतिः यज्ञस्य मिथुनं तयोः अहं देवयज्जयेति देवयज्जया मिथुनेन प्रेति भूयासं वेदः असि वित्तिः असि विधेया कर्म असि अरुणम् असि क्रियासं शनिः असि सनिता असि सनेयं घृतवन्तमिति घृतवन्तं कुलायिनं रायः पोषं सहस्रिणं वेदः ददातु वाजिनं येति व्यायतां ध्रुवा घृतेन यज्ञं यज्ञमिति यज्ञं प्रतीति देवयद्भ्य इति देवयद्भ्यः सूर्यायाः ऊदः आदित्याः उपस्थयित्युपास्थे उरुधारे चुरुधारा पृथिवी यज्ञे अस्मिन् प्रजापतेरिति प्रजापतेः विभानिति विभान् नाम लोकः तस्मिन् त्वा ददामि सह यजमानेन सत् असि सत् मे भूयाः सर्वम् असि सर्वं मे भूयाः पूर्णम् असि पूर्णं मे भूयाः अक्षितम् असि मा मे श्रेष्ठाः प्राच्यां दिशि देवाः ऋतुजः मार्जयन्तां दक्षिणायां दिशि मासाः पितरः मार्जयन्तां प्रतीच्यां दिशि गृहाः पशवः मार्जयन्ताम् उदीच्यां दिशि आपः ओषधयः वनस्पतयः मार्जयन्ताम् ऊर्ध्वायां दिशि यज्ञः संवत्सर इति संवत्सरः यज्ञपतिरिति यज्ञपतिः मार्जयन्ताम् विष्णोः क्रमः असि अभिमातिहेत्यभिमाति हा गायत्रेण छन्दसा पृथिवीम् अनुवीति क्रमे निर्भक्त इति निः भक्तः सहायं विष्णः विष्णोः क्रमः असि अभिषस्तिहेत्यभिषस्ति हा त्रैष्टुभेन छन्दसा अन्तरिक्षम् अनुवीति क्रमे निर्भक्त इति निः भक्तः सहायं विष्णः विष्णोः क्रमः असि अरातीयतः हन्ता जागतेन छन्दसा दिवम् अनुवीति क्रमे निर्भक्त इति निः भक्तः सहायं विष्णः विष्णोः क्रमः असि शत्रुयत इति शत्रुयतः हन्ता अनुष्टुभेनेत्यानुष्टुभेन छन्दसा दिशः अनुवीति क्रमे निर्भक्त इति निः भक्तः सहायं वेश्मः अगन्मा सुवः सुवः अगन्मा सन्दृश इति सन्दृशः ते मा छित्सीयत् ते तपः तस्मै ते मा येति वृक्षि शुभोरिति शुभोः असि श्रेष्ठः तस्मिनाम् आयुर्धा इत्यायुधाः असि आयुः मेधेः वर्चोधा इति वर्चः धाः असि वर्चः मयि धेहि इदम् अहम् अमुं भ्रातृव्यम् आभ्यः दिग्भ्यैति दिग्भ्यः अस्यै दिवः अस्मात् अन्तरिक्षात् अस्यै पृथिव्याः अस्मात् अन्तरिक्षात्
अन्नाद्यादित्यन्ना अद्यात् निरति भजामि निर्भक्त इति निः भक्तः सहायम् भीष्मः समिति ज्योतिषा अभवम् ऐन्द्रियम् आवृतमित्यावृतम् अन्वावर्तयित्यनु आवर्ते समिति अहं प्रजयेति प्राजया समिति मया प्रजयति प्राजा समिति अहं रायः पोषेण समिति मया रायः पोषः समिद्धैति संयुद्धः अग्ने मेदिः समेद्धेति संयेद्धा ते अग्नेदित्यासम् वसुमानिति वसुमान् यज्ञः वसीयान् भूयासम् अग्ने आयोगं शिववसे चेति सुवा ऊर्जम् इषं च नः आरे बाधस्वादुच्छुनाम् अग्ने भवस्वा स्वपा इति सो अपाः अस्मै इति वर्चः सुवीर्यमिति सो वीर्यं दधत् पोषम् लयें मये अग्ने गृहपत इति गृहपते सुगृहपतिरिति सो गृहपतिः अहं त्वया गृहपतिनेति गृहपतिना भूयासं सुगृहपतिरिति सो गृहपतिः मया त्वं गृहपतिनेति गृहपतिना भूयाः सतां हिमाः ताम् आशिषमित्या आशिषं जेति शासे तन्तवे ज्योतिष्मतीं ताम् आशिषमित्या आशिषं जेति शासे अमुष्मै ज्योतिष्मतीं कः त्वा युनक्ति सः त्वा वीति मुञ्चतु अग्ने व्रतपत इति व्रतपते व्रतम् अचारिषं तत् अशकं तत् मे अराधे यज्ञः बभूव सः येति बभूव सः प्रेति यज्ञे सः वावृधे सः देवानाम् अधिपतिरित्यधिपतिः बभूव सः अस्मान् अधिपतिरित्यधिपतिन् करोतु वयं स्यामापदयः त्रयीणाम् गोमानिति गोमाने अग्ने अभिमानित्यभिमान अस्ति यज्ञः नृवत्सखेति नृवत् सखा सदम् यत् अप्रमृश्य इत्यप्रमृश्यः इडावानिति इडावान् एषः असुरा प्रजावानिति प्रजावान् दीर्घा त्रयिः पृथुबुध्नः इति पृथुबुध्नः सभावानिति सभावान्
दर्श पूर्णमासौ कस्य वा देवाः यज्ञम् आगच्छन्तीत्यागच्छन्ति कस्य वा न बहूनां यजमानानां यः वै देवताः पूर्वः परिगृह्णातीति परिगृह्णाति सः येनाः स्वः भूते यजते एतत् वै देवानाम् आयतनमित्यायतनं यत् आहवनीय इत्याहवनीयः अन्तरा अग्नीति पशूनाम् गार्हपत्यैति गार्हपत्यः मनुष्याणाम् अन्वाहार्यपचन इत्यन्वाहार्यपचनः पितॄणाम् अग्निं गृह्णाति स्वे एव आयतन इत्यायतने देवताः परीति गृह्णाति ताः स्वः भूते यजते व्रतेन वै मेध्या अग्निः व्रतपतिरिति व्रतापतिः ब्राह्मणः व्रतभृदिति व्रताभृत् व्रतम् उपैष्यन्नित्युपैष्यन् ब्रूयात् अग्ने व्रतपत इति व्रतापते व्रतं चरिष्यामि इति अग्निः वै देवानां व्रतपतिरिति व्रतापतिः तस्मै एव प्रतिप्रोच्येति प्रतिप्रोच्य व्रतं येति लभते बर्हिषा पूर्णमास इति पूर्णमासे व्रतम् उपेति येति वत्सैः अमावास्यायामित्यमावास्यायाम् एतत् हि एतयोः आयतनमित्यायतनम् उपस्थीर्य इत्युपस्थीर्यः पूर्वः च अग्निः अपरः च इति आहुः मनुष्याः इति नो वै उपस्थीर्णमित्युपस्थीर्णम् इच्छन्ति किं वो देवाः येषां नवावसानमिति नवा अवसानम् उपेति अस्मिन् स्वः यक्ष्यमाणे देवताः वसन्ति यः एवं विद्वान् अग्निम् उपस्तृणातीत्युपस्तृणाति यजमानेन ग्राम्याः च पशवः अवरुद्ध्या इत्यवरुद्ध्याः आरण्याः च इति आहुः यत् ग्राम्यान् उपवसतीत्युपवसति तेन ग्राम्यान् अवेति रुन्धे यत् आरण्यस्य अश्नाति तेन आरण्यान् यत् अनाश्वान् उपवसेदित्युपवसेत् पितृदेवत्यै इति पितृदेवत्यः स्यात् आरण्यस्य अश्नाति इन्द्रियम् वै आरण्यम् इन्द्रियम् एव आत्मन् धत्ते यत् अनाश्वान् उपवसेदित्युपवसेत् क्षोधुकः स्यात् यद् अश्नीयात् रुद्रः अस्य पशून् अभीति मन्येत अपः अश्नाति तत् न इव असितं न इव अनसितं न क्षोधुकः भवति न अस्य रुद्रः पशून् अभीति मन्यते वज्रः वै यज्ञः क्षुतु खलु वै मनुष्यस्य भ्रातृयः यद् अनाश्वान् उपवसतीत्युपवसति वज्रेण एव साक्षादिति साक्षात् क्षुधं भ्रातृव्यम् हन्ति यः वै श्रद्धामिति श्रद्धाम् अनारभ्येत्यनारभ्य यज्ञेन यजते न अस्य इष्टाय श्रद् दधते अपः प्रेति नयति श्रद्धेति श्रद्धा वै आपः श्रद्धामिति श्रद्धाम् एव आरभ्येत्यारभ्य यज्ञेन यजते उभये अस्य देवमनुष्या इति देवमनुष्याः इष्टाय श्रद् दधते तत् आहुः अदिति वै एताः वर्तं नेदन्ति अदिति वाचं मनः वा एताः न अदिति नेदन्ति इति मनसा प्रेति नयति इयं वै मनः अनया एव येनाः प्रेति नयति अस्कन्नः विरित्यस्कन्नाः विहि भवति यः एवं वेद यज्ञायुधानीति यज्ञ आयुधानि समिति भरति यज्ञः वै यज्ञायुधानीति यज्ञ आयुधानि यज्ञम् एव तत् समिति भरति यत् एकमेकमित्येकम् एकम् संभरेदिति संभरेत् पितृदेवत्यानीति पितृदेवत्यानि स्युः यत् सः सर्वाणि मानुषानि द्वे द्वे इति द्वे द्वे समिति भरति याज्यानुवाक्ययोरिति याज्या अनुवाक्ययोः एव रूपं करोति अथो इति मिथुनम् एव यः वै दश
यज्ञायुधानीति यज्ञा आयुधानि वेदः मुखतः वेद मुखतः अस्य यज्ञः कल्पते एस्भ्यः च कपालानि च अग्निहोत्र हवनीत्यग्निहोत्र हवनी च शूर्पं च कृष्णाजिनमिति कृष्णा अजिनं च संज्ञा च उलूखलं च मुसलं च दृशत् च उपला च एतानि वै दश यज्ञायुधानीति यज्ञा आयुधानि यः एवं वेद मुखतः अस्य यज्ञः कल्पते यः वै देवेभ्यः प्रतिप्रोच्येति प्रतिप्रोच्य यज्ञेन यजते जुषन्ते अस्य देवाः हव्यं हविः निरूप्यमानमिति निः उप्यमानम् अभीति मन्त्रयेत अग्निं होतारं इह तं हुवे इति देवेभ्यः एव प्रतिप्रोच्येति प्रतिप्रोच्य यज्ञेन यजते दुषन्ते अस्य देवाः हव्यं एषः वै यज्ञस्य ग्रहः गृहीत्वा एव यज्ञेन यजते एतत् उदित्वा वाचं यच्छति यज्ञस्य धृत्यै अथो इति मनसा वै प्रजापतिरिति प्रजापतिः यज्ञम् अतनुत मनसा एव तत् यज्ञं तनुते रक्षसाम् अनन्वचारायेत्यननु अवचाराय यः वै यज्ञं योगे आगत इत्यागते युनक्ति युङ्क्ते युञ्जानेषु कः त्वा आयुनक्ति सः त्वा आयुनक्तु इति आह प्रजापतिरिति प्रजापतिः वै कः प्रजापतिनेति प्रजापतिना आयेव येनं युनक्ति युङ्क्ते युञ्जानेषु प्रजापतिरिति प्रजापतिः यज्ञान् असृजत अग्निहोत्रमित्यग्निहोत्रं च अग्निष्टोममित्यग्निस्तोमं च पौर्णमासीमिति पौर्णमासीं च उक्थ्यं च अमावास्यामित्यमावास्यां च अतिरात्रमित्यतिरात्रं च तान् उदिति अमिमीत यावत् अग्निहोत्रमित्यग्निहोत्रम् आसीत् तावान् अग्निष्टोम इत्यग्निस्तोमः यावती पौर्णमासीति पौर्णमासी तावान् उक्थ्यः यावती अमावास्येत्यमावास्या तावान् अतिरात्र इत्यतिरात्रः यः एवं विद्वान् अग्निहोत्रमित्यग्निहोत्रं जुहोति यावत् अग्निष्टोमेनेत्यग्नि सोमेन उपाप्नोतीत्युपाप्नोति तावत् उपेति आप्नोति यः एवं विद्वान् पौर्णमासीमिति पौर्णमासी यजते यावत् उक्षेन उपाप्नोतीत्युपाप्नोति तावत् उपेति आप्नोति यः एवं विद्वान् अमावास्यामित्यमावास्यां यजते यावत् अतिरात्रेणेत्यतिरात्रेण उपाप्नोतीत्युपाप्नोति तावत् उपेति आप्नोति परमेष्ठिनः वै एषः यज्ञः अग्रे आसीत् तेन सह परमां काष्ठाम् अगच्छत् तेन प्रजापतिमिति प्रजापतिं निरवासाय यदिति निः अवासायेत् तेन प्रजापतिरिति प्रजापतिः परमां काष्ठाम् अगच्छत् तेन इन्द्रं निरवासाय यदिति निः अवासायेत् तेन इन्द्रः परमां काष्ठाम् अगच्छत् तेन अग्निसोमावित्यग्नि सोमो निरवासाय यदिति निः अवासायेत् तेन अग्निसोमावित्यग्नि सोमो परमां काष्ठाम् अगच्छतां यः एवं विद्वान् दर्शपूर्णमासाविति दर्श पूर्णमासौ यजते परमाम् एव काष्ठां गच्छति यः वै प्रजातेनेति प्रजातेन यज्ञेन यजते प्रेति प्रजयेति प्रजया पशुभिरिति पशुभिः मिथुनैः जायते द्वादश मासाः संवत्सर इति संवत्सरः द्वादश द्वन्द्वानीति द्वानि दर्श पूर्णमासयोरिति दर्श पूर्णमासयोः तानि सम्पाद्यानीति सम्पाद्यानि इति आहुः वत्सं
च उपावसर्जतीत्युपा अवसर्जति उखां च अधीति श्रयति अवेति च हन्ति दृषदो च समाहन्तीति सम् आहन्ति अधीति च वपदे कपालानि च उपेति दधाति प्रोडासं च अधिश्रयतीत्यधिश्रयति आज्यं च स्तम्भयजुरिति स्तम्भयजुः च हरति अभीति च गृह्णाति वेदिं च परिगृह्णातीति परिगृह्णाति पत्नीं च समिति नक्ष्यति प्रोक्षणीरिति उक्षणीः च आसादयतीत्यासादयति आज्यं च एतानि वै द्वादश द्वन्द्वानीति द्वन्द्वानि दर्श पूर्णमासयोरिति दर्श पूर्णमासयोः तानि यः एवं सम्पाद्येति सम्पाद्य यजते प्रजातेनेति प्रजातेन एव यज्ञेन यजते प्रेति प्रजयेति प्रजया पशुभिरिति पशुभिः मिथुनैः जायते ध्रुवः असि ध्रुवः अहं सजातेष्विति सा जातेषु भूयासम् इति आह ध्रुवान् एव येनान् कुरुते उग्रः असि उग्रः अहं सजातेष्विति सा जातेषु भूयासम् इति आह अप्रतिवादिन इत्यप्रतिवादिनः एव येनान् कुरुते अभिभूरित्यभिभूः असि अभिभूरित्यभिभूः अहं सजातेष्विति सा जातेषु भूयासम् इति आह यः एव येनं प्रत्युत्पिपीत इति प्रति उत्पिपीते तम् उपेते अस्यते युनज्मि त्वा ब्रह्मणा दैव्येन इति आह एषः वै अग्नेः योगः तेन एव येनं युनक्ति यज्ञस्य वै समृद्धेनेति समृद्धेन देवाः स्वर्गमिति सुवहागं लोकम् आयन् यज्ञस्य विरुद्धेनेति विरुद्धेन असुरान् परेति अभावयन् यत् मे अग्ने अस्य यज्ञस्य ऋष्यात् इति आह यज्ञस्य एव तत् समर्थेनेति समृद्धेन यजमानः स्वर्गमिति सुवहागं लोकम् एति यज्ञस्य विरुद्धेनेति विरुद्धेन भ्रातृव्यान् परेति भावयति अग्निहोत्रमित्यग्निहोत्रम् एताभिः व्याहृतिभिरिति व्याहृतिभिः उपेति साधयेत् यज्ञमुखमिति यज्ञमुखं वै अग्निहोत्रमित्यग्निहोत्रम् ब्रह्म एताः व्याहृतय इति व्याहृतयः यज्ञमुख इति यज्ञमुखे एव ब्रह्म कुरुते संवत्सर इति संवत्सरे पर्यागत इति पर्यागते एताभिः एव उपेति साधयेत् ब्रह्मणा एव उभयतः संवत्सरमिति संवत्सरं परिधि गृह्णाति दर्शपूर्णमासाविति दर्शपूर्णमासौ चातुर्मास्यानीति चातुर्मास्यानि आलभमान इत्यालभमानः एताभिः व्याहृतिभिरिति व्याहृतिभिः हविगुंसीयेति साधयेत् चातुर्मास्यानीति चातुर्मास्यानि ब्रह्म एताः व्याहृतय इति व्याहृतयः यज्ञमुख इति यज्ञमुखे एव ब्रह्म कुरुते संवत्सराशीः गच्छति निरिति सामिधेनेः अनुवक्ष्यन्नित्यनुवक्ष्यन् एताः व्याहृतिरिति आहृतेः पुरस्ताद् दध्यात् ब्रह्म एव प्रतिपदमिति प्रतिपदं कुरुते तथा ब्राह्मणः साशीर्केनेति सा आशीर्केन यज्ञेन यजते यं कामयेत यजमानं भ्रातृव्यम् अस्य यज्ञस्य आशीरित्या आशीः गच्छेत् इति तस्य एताः व्याहृतिरितिव्याहृतिः पुरोऽनुवाक्यायामिति पुरः अनुवाक्यायां तद्ध्याते भ्रातृव्यदेवत्येति भ्रातृव्यदेवत्या वै पुरोऽनुवाक्येति पुरः अनुवाक्या भ्रातृव्यम्
एव अस्य यज्ञस्य रोचनो रोचमानः शोभनः शोभमानः कल्याणः
आशीरित्यासीः गच्छति यान् कामयेता यजमानान् समावतीयेनान् यज्ञस्य आशीरित्यासीः गच्छेत् इति तेषां एताः व्याहृतिः पुरोऽनुवाक्याया इति पुरः अनुवाक्यायाः अर्धर्च इत्यर्धर्चे एकां दध्यात् याज्यायै पुरस्तात् एकां याज्यायाः अर्धर्च इत्यर्धर्चे एकां तथा आयेनान् समावती यज्ञस्य आशीरित्यासीः गच्छति यथा वै पर्जन्यः सुवृष्टमिति सुवृष्टं वर्षति एवं यज्ञः यजमानाय वर्षति स्थलया उदकं परिगृह्णन्तीति परिगृह्णन्ति आशिषेत्याशिषा यज्ञं यजमानः परीति गृह्णाति मनः असि प्राजापत्यमिति प्राजापत्यं मनसा मा भूतेन येति विषा इति आह मनः वै प्राजापत्यमिति प्राजापत्यं प्राजापत्य इति प्राजापत्यः यज्ञः मनः एव यज्ञम् आत्मन् धत्ते वाक् असि ऐन्द्रि सपत्नक्षयनीति सपत्नक्षयनी वाचा मा इन्द्रियेण येति विषा इति आह ऐन्द्री वै वाक् वाचम् एव ऐन्द्रीम् आत्मन् धत्ते यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्त वैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा వలచిన దానవు చేరి విన్నవిల్చవే సిగ్గువడని కేటికి చీరు మూరుగా వలచిన దానవు వేరు లేకప్పటి నుండి వేళగాచుకున్న దానవు నేరుపుతో నన్ను చూచి నీ వేళలోగేవు వేరు లేకప్పటి నుండి వేళగాచుకున్న దానవు నేరుపుతో నన్ను చూచి నీ వేళలోగేవు అలమేలు మంగను నేనైతిగాక నిలుచుండి నన్ను చూచి నీకేలాలోగను ఎనసి కాగిలిల్చవే ఏ కదగని కేటికి పనిబడి ఎట్టే ఆశపడదానవు ఎనసి
ఆశపడదానవు మునుపే నన్ను గూడి నిమ్ముల శ్రీ వెంకటేశుడు నిన్ను నాతడే గూడి నీవేలలోగేవు మునుపే నన్ను గూడి నిమ్ముల శ్రీ వెంకటేశుడు నిన్ను నాతడే గూడి నీవేలలోగేవు అలమేలు మంగను నేనైదెనైదిగాక నిల్లుచుండి నన్ను చూచి నీకేలలోగను అలమేలు మంగను నేనైదెనైదిగాక నిల్లుచుండి